श्रीः श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीसुदर्शनसहस्रनामस्तोत्रम्। कैलासशिखरे रम्ये मुक्तामाणिक्यमण्डपे रत्नसिंहासनसीनं प्रमतेः परिवारितं भर्तारं सर्वधर्मज्ञं पार्वती परमेश्वरं बुद्धाञ्जलिपुटा भूत्वा प्रपञ्चविनयान्विता। पार्वती उवाच यत्त्वयोक्तं जगन्नाथ सुभृशं क्षेममिच्छतां सौदर्शनमृते शास्त्रं नास्ति चान्यदिति प्रभो तत्र काचिद्विवक्षास्ति तमर्थं प्रतिमे प्रभो। एवमुक्तस्त्वहिर्बुद्ध्यः पार्वतीं प्रत्युवाच ताम्। अग्निर्बुद्ध्य उवाच संशयो यदि ते तत्र तं ब्रूहि त्वं वरानने। इत्येवमुक्त्वा गिरिजा गिरीशने महात्मना पुनर्होवाच सर्वज्ञं ज्ञानमुद्राधरं पतिं। पार्वती उवाच लोके सौदर्शनं मन्त्रं यन्त्रं तत्तत्प्रयोगवत् सर्वं विज्ञातुमप्यत्र यथा वत्स मुनिष्ठितुम् अतिवेलमशक्तानां तन्मार्गं वृषमिच्छतां को मार्गः का गतिस्तेषां कार्यसिद्धिः कथं भवेत् एतन्मे ब्रूहि लोकेश त्वदन्यः को वदेदमुम्। अहिर्बुद्ध्य उवाच अहं ते कथयिष्यामि सर्वसिद्धिकरं पुरम् अनायासेन यज्ञत्वा नरसिद्धिमाप्नुयात् तच्च सौदर्शनं गुह्यं दिव्यं नाम सहस्रकं नियमात् पठतां नृणां चिन्तितार्थप्रदायकं तस्य नाम सहस्रस्य सोऽहमेव शिरीरितः छन्दोऽनुष्टुप्देवता तु परमात्मा सुदर्शनः स्रां बीजं ह्रीं हेतुशक्तिस्या श्रीं कीलकमुदाह्यतं समस्ताभीष्टसिद्ध्यर्थे विनियोग उदाह्यतः शङ्खं चक्रं च चापादिध्यानमस्य समीरितम् अस्य श्रीसुदर्शनसहस्रनामस्तोत्रमहामन्त्रस्य अहिर्बुद्ध्यो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीसुदर्शनः परमात्मा देवता स्रां बीजं ह्रीं शक्तिः श्रीं कीलकं समस्ताभीष्टसिद्ध्यर्थे सहस्रनामपारायणे विनियोगः ध्यानं शङ्खं चक्रं च चापं परशुमसिमिषुं शूलपाशाङ्कुशाग्रिं बिभ्राणं वज्रकेटौ हलमुसलगदाकुन्तमत्युग्रद्रष्टं ज्वालाकेशं त्रिनेत्रं ज्वलदनलभ्यं हारकेयूरभूषं ध्यायेत् षट्कोणसंस्थं सकलरिपुजन प्राणसंहारचक्रम्। श्रीचक्रः श्रीकरः श्रीशः श्रीविष्णुः श्रीविभावनः श्रीमदान्यहरः श्रीमान् श्रीवत्सकृतलक्षणः श्रीनिधिः श्रीवरस्रग्वी श्रीलक्ष्मीकरपूजितः श्रीरथः श्रीविभुसिन्धुकन्यापतिरथोक्षजः अच्युतश्चाम्बुजग्रीवः सहस्रसनातनः समर्चितो वेदमूर्तिः समतीतसुराग्रजः षट्कोणमध्यगो वीरः सर्वगोष्ठभुजः प्रभुः चण्डवेगो भीमरवः शिपिविष्टार्चितो हरिः शाश्वतः सकलश्यामः श्यामलशकटार्दनः दैत्यारिशारदस्कन्दः शकटाक्ष शिरीषकः शारभारिर्भक्तवश्यः शशाङ्को वामनो व्ययः वरूतिवार्जः कञ्चलोचनो वसिदाधिपः वरेण्यो वाहनोऽनन्तः चक्रपाणिर्दाग्रजः गभीरो रोलवादीशो गदापाणिस्सुलोचनः सहस्राक्ष चतुर्बाहु शङ्कुचक्रगदाधरः भीषणो भीतिदो भद्रो भीमो भीष्टफलप्रदः भीमार्चितो भीमसेनो भानुवंशप्रकाशकः प्रह्लादवरः फाललोचनो लोकपूजितः उत्तरामानदो माने मानवाभीष्टसिद्धितः भक्तपालः पापहारी फलदो दहनध्वजः हरीशः कनको दाता कामपालः पुरातनः अक्रूरः क्रूरजनकः क्रूरद्रंष्टः कुलाधिपः क्रूरकर्मा क्रूररूपी क्रूरहारी कुशेशयः मन्दरो मानिनीकान्तो मधुहा माधवप्रियः सुप्रतत स्वर्णरूपी बाणसुर भुजान्तकृत् धराधरो दानवारिः दुने धनुजेन्द्रारिपूजितः भाग्यप्रदो महासत्त्वो विश्वात्मा विगतज्वरः सुराचार्यार्चितो वश्यो वासुदेवो वसुप्रदः वसुन्धरो वायुवेगो वराहो वर्णालयः प्रणतार्तिहरश्रेष्ठः शरण्यः पापनाशनः पावको वारणाद्रीशो वैकुण्ठो वीतकल्मषः वज्रद्रंष्टो वज्रनको वायुरूपी निराश्रयः निरीहो निस्पृहो नित्यो नीतिज्ञो नीतिभावनः निरूपो नारदनुतो
नकुलाचलवासकृत् नित्यानन्दो बृहद्भानुः बृहतीशः पुरातनः निदेनामदिपोनन्तो नरकार्णवतारकः अगाधो विरलोर्मर्त्यो ज्वलाकेशः खगार्चितः तरुणस्तनुकृद्रक्तः परमश्चित्तसम्भवः चिन्त्यस्सन्त्यनिधिस्साग्रः चिदानन्दशिवप्रियः शिंशुमारशतमकः शातुकुम्भनिभप्रभः भोक्तारुणेशो बलवान् बालग्रहनिवारकः सर्वारिष्टप्रशमनो महाभयनिवारकः बन्धुसबन्धु सुप्रीतः सन्तुष्टसुरसन्नुतः बीजकोशो भगो भानुः अमितार्चिरपाम्पतिः सुयज्ञो ज्योतिषः शान्तो विरूपाक्ष सुरेश्वरः वह्निप्राकारसंभीतो रत्नगर्भः प्रभाकरः सुशीलसुभगस्वच्छः सुमुखसुखदः सुखी महासुरश्चिरचेता पाकशासनवन्दितः शतमूर्तिसहस्रासै हिरण्यज्योतिरव्ययः मण्डली मण्डलाकारः चन्द्रसूर्याग्रिलोचनः प्रपञ्चनस्तीक्ष्णधारः प्रशान्तशारदाप्रियः भक्षप्रियो बलिहरो लावण्यो लक्षणप्रियः विमनो दुर्लभः सौम्य सुलभो भीमविक्रमः जितमन्युर्जितारातिः महाक्षो भृगुपूजितः तत्त्वरूपस्तत्त्ववेदी सर्वतत्त्वप्रतिष्ठितः भावज्ञो बन्धुजनको दीनबन्धुः पुराणवित् सश्रेषो निर्मदो नेता नरो नानासुरप्रियः नाभिचक्रो नता मित्रो नदीशकरपूजितः दमनः कालिकः कर्मी कान्तः कालार्दनः कविः कमनीयाकृतिः कालः कमलासनसेवितः कृपालुः कपिलः कामी कामितार्थप्रदायकः धर्मसेतुर्धर्मपालो धर्मी धर्ममयः परः आनन्दमयो दिव्यो ब्रह्मरूपी प्रकाशकृत् सर्वयज्ञमयो यज्ञो यज्ञभुग्यज्ञभावनः ज्वालाजिह्नशिखामौलिः सुरकार्यप्रवर्तकः कलाधारसुरारिघ्नः कोपः कालरूपभृत् वह्निध्वजो वह्निसखो वञ्जुलद्रुममूलगः दक्षः दानकारी च नरो नारायणप्रियः दैत्यदण्डधरो दन्तः शुभाङ्गशुभदायकः लोहिताक्षो महारौद्रो मायारूपधरः खगः उन्नतो भानुजः साङ्गो महाचक्रः पराक्रमी अग्रीशोऽग्री मयस्त्वग्रिलोचनोऽग्रि समप्रभः अग्रिवानग्रिरसनो युद्धसेवी रविप्रियः आश्रिता घोगविध्वंसी नित्यानन्दप्रदायकः असुरग्नो महाबाहु भीमकर्मा शुभप्रदः शशाङ्कप्रणवाधारः समस्ता शीविशापः अर्को वितर्को विमलो बिलगो बादरायणः बधिरश्चक्रबालः षट्कोणान्तर्गतशिखी दृढदत्त्वा षोडशाक्षो दीर्घबाहुर्धरीमुखः प्रसन्नो वामजनको निम्नो नीतिकरशुचिः नरभेदी सिंहरूपी पुराधीशः पुरन्दरः रविस्तुतो यूतपालो यूतपरिसतां गतिः ह्यशिकेशो धृतिमूर्तिः दिरष्ट्यायुधबुर्धरः दिवाकरो निशानातो दिलीपार्चितविग्रहः धन्वन्तिरि श्यामलारिः भक्तशोकविनाशकः रिपुप्राणहरो जेता शूरश्चातुर्विग्रहः विधाता सच्चिदानन्दः सर्वदुष्टनिवारकः उल्को महोल्को रक्तोल्कः सहस्रोल्कशतार्चितः बुद्धो बौद्धहरो बौद्धजनमोहो बुधाश्रयः पूर्णबोधः पूर्णरूपः पूर्णकामो महाद्युतिः पूर्णमन्त्रः पूर्णगात्रः पूर्णषड्गुण्यविग्रहः पूर्णनेमिः पूर्णनाभिः पूर्णाशी पूर्णमानसः पूर्णसारः पूर्णशक्तिः रङ्गसेवी रणप्रियः पूरिताशोरिष्टता पूर्णातः पूर्णभूषणः पद्मगर्भः पारिजातः परामित्रशराकृतिः भूभूद्रुपः पुण्यमूर्तिः भूभृतां पतिराशुगः भाग्योदयो भक्तवश्यो गिरिज्वालभप्रियः गविष्ठो गजमनी च गमनागमनप्रियः ब्रह्मचारी बन्धुमानी सुप्रतीकसुविक्रमः शङ्कराभीष्टदो भव्यः साचिव्यसव्यलक्षणः महाहंससुखकरो नाभागतनयार्चितः कोटिसूर्यप्रभो दीप्तिः विद्युत्कोटिसमप्रभः वज्रकल्पो वज्रसारो वज्रनिर्घातनिस्वनः गिरीशमानदो मान्यो नारायणकरालयः अनिरुद्धः परामर्शी उपेन्द्रः पूर्णविग्रहः आयुर्देशशतारिघ्नः शमनशतसैनिकः सर्वासुरवध्योद्युक्तः सूर्यदुर्मानभेदकः राहुविश्लोषकारी च काशीनगरदाहकः पीयूषांशः परज्योतिः सम्पूर्णक्रतुभुक्तिप्रियः
मान्दातु वरद शुद्धो हरस्येव्यश्चीष्टदः सहिष्णुः फलभुग्वीरो लोकनायकः दुर्वासमनिद परपट्नो जयदो विजयप्रियः सुराधीशो सुरारातिः गोविन्दकरभूषणः रथरूपी रथाधीशः कालचक्रः कृपानिधिः चक्ररूपधरो विष्णुः स्थूलसूक्ष्मशिखिप्रभः शरणागतसन्त्राता वेतालारिर्महाबलः ज्ञानदो वाक्पतिर्मानी महावेगो महामनिः विद्युत्केशो विहारेशो पद्मयोनिश्चतुर्भुजः कामात्मा कामदः कामे कालनेमि शिरोहरः शुभ्रशुचिशनासीरः शुक्रमित्र शुभाननः वृषकार्यो वृषारातिः वृषभेन्द्रः सुपूजितः विश्वम्भरो वीतिहोत्रो वीर्यो विश्वजनप्रियः विश्वकृद्दिश्चपो विश्वहर्ता साहस कर्मकृत् बाणबाहुहरो ज्योतिः परमात्मा शोकनाशनः विमलाधिपतिः पुण्यः ज्ञाता ज्ञेयः प्रकाशकः म्लेच्छप्रहारी दुष्टज्ञः सूर्यमण्डलमध्यगः दिगम्बरो वृषाद्रीशो विविधायुधरूपकः सत्त्ववान् सत्त्ववागीशः सत्यधर्मपरायणः रुद्रप्रीतिकरो रुद्रवरदो ऋग्विभेदकः नारायणो नक्रभेदी गजेन्द्रपरिमोचकः धर्मप्रियश्चडाधारो वेदात्मा गुणसागरः गदामित्रः पृथुभुजो रसातलविभेदकः तमोवैरी महातेजो महाराजो महातपः समस्तारिहर शान्तः क्रूरो योगेश्वरेश्वरः स्थविर्स्वर्णवर्णाङ्गः शत्रुसैन्यविनाशकृत् प्राज्ञो विश्वतनुत्राता श्रुतिस्मृतिमयः कृति व्यक्ताव्यक्तस्वरूपोंस कालचक्रः कलानिधिः महाद्युतिरमेयात्मा वज्रनेमिः प्रभानिधिः महास्फुल्लिङ्गधाराक्षे महायुद्धकृतच्युतः कृतज्ञः सहनो वाग्मी ज्वालामालाविभूषकः चतुर्मुखनुतः श्रीमान् व्राजिष्णुर्भक्तवत्सलः चातुर्यगमनश्चक्री चतुर्वर्गप्रदायकः विचित्रमाल्याभरणः तीक्ष्णधारसुरर्चितः युगकृत् युगपालाश्च युगसन्धिर्युगान्तकृत् सुतीक्ष्णनारगणो गम्यो बलिध्वंसी त्रिलोकपः त्रिनेत्र श्रीजगद्वन्द्वः तृणीकृतमहासुरः त्रिकालज्ञः स्त्रीलोकज्ञः त्रिनाभिश्रीजगत्प्रभुः सर्वमन्त्रमयो मन्त्रसर्वशत्रुनिबर्हणः सर्वगसंवर्तवित्सौम्यः सर्वलोकहितङ्करः आदिमूलसद्गुणाढ्यो वरेण्य श्रीगुणात्मकः ध्यानगम्यः कल्मषग्नः कलिगर्वप्रभेदकः कमनीयतनुत्राणः कुण्डलीमण्डिताननः सुकण्डीकृतचण्डेशः सुसन्त्र षडाननः विषादीकृतविघ्नेशो विगतानन्दनन्दिकः मतितप्रमतव्यूह प्रणतप्रमताधिपः प्राणभिक्षाप्रदोऽनन्तो लोकसाक्षी महास्वनः मेधावी शाश्वतो क्रूरकर्मा पराजितः हरिदृष्टो प्रमेयात्मा सुन्दरशत्रुतापनः योगयोगीश्वराधीशो भक्ताभीष्टप्रपूरकः सर्वकामप्रदो चिन्त्य शुभाङ्गः कुलवर्धनः निर्विकारो नन्तरूपो नरनारायणप्रियः मन्त्रयन्त्रस्वरूपात्मा वरमन्त्रप्रभेदकः भूतवेतालविध्वंसी चण्डकूशमण्डखण्डनः शकलीकृतमारीचौ भैरवग्रहभेदकः चूर्णीकृतमहाभूतः कबलीकृतदुर्ग्रहः सदुर्ग्रहो जम्बभेदी सूचीमुखनिषूदनः वृकोदरबलोद्वर्ता पुरन्दरबलानुगः अप्रमेयबलस्वामी भक्तप्रीतिविवर्धनः महाभूतेश्वरशूरो नित्यशारादविग्रहः धर्मात्यजो विधर्मज्ञः सुधर्मस्थापकशिवः विधुमज्ज्वलनो भानुः भानुमान् भास्वतांपतिः जगन्मोहनपाटीरः सर्वोपद्रवशोधकः कुलीशाभरणो ज्वालावृत सौभाग्यवर्धनः ग्रहप्रध्वंसकस्त्वात्मरक्षको धारणात्मकः संतापनो वज्रसारः सुमेधामृतसागरः संतानपञ्जरो बाणताटङ्गो वज्रमालिकः मेखलाग्रिशिखो वज्रपञ्चरसुराङ्कुशः सर्वरोगप्रशमनो गान्धर्वविशिखाकृतिः प्रमोहमण्डलो भूतग्रह शृङ्गलकर्मकृत् कलावृतो महाशङ्खकृदारण शल्पचन्द्रिकः चेतनोद्धारकशल्यक्षुद्रोन्मूलनतत्परः बन्धनावरणशल्यकृन्तनो वज्रकीलकः प्रतीकबन्धनो ज्वालामण्डलशस्त्रधारकः इन्द्राक्षिमालिकः कृत्यादण्डश्चित्तप्रभेदकः
गुरि कस्सर्वबन्धो वज्रभेदकः लघुसन्तानसङ्कल्पो बद्धग्रहविमोचनः मौलिकानञ्जनसन्दाता विपक्षमतभेदकः दिग्बन्धनकरसूचीमुखाग्रिश्चित्तबन्धकः चोराग्रिमण्डलाकारः परकङ्कालमर्दनः तान्त्रिकशत्रुवंशग्नो नानानिगलमोचकः समस्तलोकसारङ्गः सुमहाविषदूषणः सुमहामेरुदोकोदण्डः सर्ववश्यकरेश्वरः निखिलाकर्षणपटुः सर्वसम्मोहकर्मकृत् संस्तम्भनकर सर्वभूतोच्चाटनतत्परः यक्षरक्षो गणध्वंसी महाकृत्या प्रदाकः अहितामयकरी च द्विषन्मारणकारकः एकायन गदामित्र विद्वेषण परायणः सर्वार्थसिद्धितो दाता विदाता विश्वपालकः विरूपाक्षो महावक्षो वरिष्ठो माधवप्रियः अमित्रकर्षण शांत प्रशांत प्रणतार्तिः रमणीयो रणोत्साहो रक्षाक्षो रणपण्डितः रणान्तक्रुद्धातकरो रतांगो रविपूजितः वीरः विविधाकारः वरुणाराधितो वशी सर्वशस्त्रुवधाकांक्षी शक्तिमान् भक्तमानः सर्वलोकधरः पुण्यः पुरुषः पुरुषोत्तमः पुराणः पुण्डरीकाक्षः परमर्मप्रभेदकः वीरासनगतो वर्षी सर्वाधारो निरङ्कुशः जगद्रक्षो जगन्मूर्तिः जगदानन्दवर्धनः शारदश कटारातिः शङ्करशकटाकृतिः विरक्तो रक्तवर्णाढ्यो रामसायकरूपभृत् महावारः द्रंष्टात्मा नृसिंह नकरात्मकः समुद्रमोक्षदो वन्दो विहारी वीतकल्मषः गंभीरो गर्भगो गोप्ता गभस्ति गुह्यको गुरुः श्रीधरश्चीरतश्चान्तः शत्रुघ्न शत्रुगोचरः पुराणो विवतो वीरो पवित्रश्चरणाह्यहवः महाधीरो महावीर्यो महाबलपराक्रमः सुविग्रहो विग्रहज्ञः सुमानी मानदायकः मायी मयापहो मन्त्री मान्यो मानविवर्धनः शत्रुसंहारकशूरः शुक्रारि शंकरार्चितः सर्वाधारः परज्योतिः प्राणः प्राणमृदच्युतः चंद्रधामा प्रतिद्वन्द्वः परमात्मा सुदुर्गमः विशुद्धात्मा महातेजः पुण्यश्लोकः पुराणवित् समस्तजगदाधारो विजेता विक्रमः क्रमः आदिदेवो ध्रुवो दृश्यः सात्विकः प्रीतिवर्धनः सर्वलोकाश्रयः सेव्यः सर्वात्मा वंशवर्धनः दुरादर्शः प्रकाशात्मा सर्वदृक् सर्ववित्समः सद्गति सत्त्वसम्पन्नो नित्यसङ्कल्पकल्पकः वर्णी वाचस्पतिर्वाग्मी महाशक्तिः कलानिधिः अन्तरिक्षगतिः कल्यः कलिकालुष्यमोचनः सत्यधर्मः प्रसन्नात्मा प्रकृष्टो व्योमवाहनः शीतधारशिखी रौद्रो भद्रो रुद्र सुपूजितः दरीमुखारिर्जम्बग्रो वीरः वासवप्रियः दुस्तरस्सु दुरारोहो दुर्ज्ञो दुष्टनिग्रहः भूतावासो भूतहंता भूतेशो भूतभावनः भावज्ञो भवरोगज्ञो मनोवेगी महाभुजः सर्वदेवमयः कान्तः स्मृतिमानः सर्वपावनः नीतिमान् सर्वजित्सौम्यो महर्षरपराजितः रुदाम्बरीशवरदो जितमायः पुरातनः अद्यान्तमनिलो भोक्ता सम्पूर्ण सर्वकामदः सत्योच्चरो गभीरात्मा विश्वभर्ता मरीचिमान् निरंजनो जितप्रांशुः अग्निगर्भोऽग्निगोचरः सर्वजित्सम्भवो विष्णुः पूज्यो मन्त्रविदग्र्यः शतावर्तः कलानाथः कालः कालमयो हरिः अरूपो रूपसम्पन्नो विश्वरूपो विरूपकृत् स्वाम्यात्मा समरलक्ष्लागी सुव्रतो विजयान्वितः चण्डकचण्डीकिरणः चतुरश्चारणप्रियः पुण्यकीर्तिः परामर्शी नृसिंहो नोविमध्यकः यज्ञात्मा यज्ञसङ्कल्पो यज्ञकेतुर्महेश्वरः जितारियज्ञनिलयः शरणशकटाकृतिः उत्तमोऽनुत्तमोऽनङ्गः साङ्गसर्वाङ्गशोभनः कालाग्रिः कालनेमिघ्नः कामे कारुण्यसागरः रमानन्दकरो रामो रजनीशान्तरस्थितिः संवर्त स्मरान्वेषी द्विशत् प्राणपरिग्रह महाभिमानी संदाता सर्वाधीशो महागुरुः सिद्ध सर्वजगद्योनिः सिद्धार्थ सर्वसिद्धिदः चतुर्वेदमयशास्ता सर्वशास्त्रविशारदः तिरस्कृतार्
क तेजस्को भास्करादित शुभः व्यापी विश्वं वरो व्यग्रह स्वयं ज्योतिर्नन्तकृत् जयशीलो जयाकांक्षी जातवेदो जयप्रदः कविः कल्याणदः काम्यो मोक्षदो मोहनाकृतिः कुङ्कुमारुण सर्वाङ्गः कमलाक्षः कवीश्वरः सुविक्रमो निष्कलङ्को विश्वक्सेनो विहारकृत् कदम्बरासुर विध्वंसी केतन ग्रहदाहकः जगुत्सुग्नस्तीक्ष्णधरो वैकुण्ठभुजवासकृत् सारज्ञः करुणामूर्तिः वैष्णवो विष्णुभक्तिदः सुकृतज्ञो महोदारो दुष्कृतज्ञसुविग्रहः सर्वाभीष्टप्रदोऽनन्तो नित्यानन्दगुणाकरः चक्रीकृन्तधरः खड्गी परश्चतधरोऽग्रिभृत् धृताङ्गकुशो दन्दधरः शक्तिहस्त सुषङ्गभृत् धन्वी धृतमहापाशो हलिमुसलभूषणः गदायुधधरो वज्री महाशूलसद्भुजः समस्तायुधं सम्पूर्णं सुदर्शनमहाप्रभुः फलश्रुतिः इति सौदर्शनं दिव्यं गुह्यं नाम सहस्रकं सर्वसिद्धिकरं सर्वयन्त्रमन्त्रात्मकं परम् एकन्नाम सहस्रं तु नियमादः पठेत् सुधीः शृणोति वा श्रावयति तस्य सिद्धिः करस्थिता दैत्यानां देवशत्रूणां दुर्जयानां महोजसां विनाशार्थमिदं देवी हरेरासादितं मया शत्रुसंहारकमिदं सर्वदा जयवर्धनं जलशैलमहारण्यदुर्गमेषु महापति भक्तङ्करेषु चापत्सु सम्प्राप्तेषु महत्सु स यः संस्कृतपठनं कुर्यात् तस्य नैव भवेद्भयम् ब्रह्मज्ञश्च पशुज्ञश्च माता पितृविनिन्दकः देवानां दूषकश्चापि गुरुतल्पगतोऽपि वा जप्त्वा सकृदिमं स्तोत्रं मुच्यते सर्वकिल्बिषैः तिष्ठन् गच्छन् स्वपन् भुञ्जन् जाग्रन्नपि हसन्नपि सुदर्शन नृसिंहेति यो वदेतु सकृन्नरः स वै न लिप्यते पापै भुक्तिमुक्तिश्च विन्दति आदायो व्याधयः सर्वे रोगो रोगादिदेवताः शीघ्नं नश्नन्ति ते सर्वे पठनादस्य वै नृणां बहुनात्र किमुक्तेन जप्त्वेदं मन्त्रपुष्कलं यत्र मन्त्यश्चरेत्तत्र रक्षति श्रीसुदर्शनः इति श्रीसुदर्शनसहस्रनामस्तोत्रं समाप्तम्।